पश्यामि, अहं भवते प्रेषयितुं प्रयत्नं करिष्यामि। अस्तु, अहमपि आरब्धवान् अस्मि। रैट्, गुड्, ओके। एकनिमेषः मम, रैट्, एकनिमेषः। गृहे अस्मि चेत् नागपुरमिव नास्ति, कोलाहलः भवति, सूचनीयं भवति, शब्दं न कुर्वन्तु इति। अस्तु, तर्हि वात अतिसार वात अतिसार इत्यादिषु तत्र किं भवति? वात अतिसार आभ्यां किं भवति? मत्वर्थे इनि स्यात् इति तत्र प्रकृते कुक् च इत्यर्थः। कुकि ककारः इत् उकारः उच्चारणार्थः इति उक्तम्। तर्हि कथम् उदाहरणं भवति तत्र पश्यामः। वातकी इति उदाहरणं। वातकी, वातकी इत्यस्य किं भवति? वातकी इत्यस्य यस्य वातरोगः अस्ति, वातकी इत्युक्ते वातरोगवान् इत्यर्थः। वातरोगवान् इत्यर्थः। वातरोगः, वातः अस्य अस्ति, वातः अस्य अस्ति, वातः अस्य अस्ति इत्यर्थे वातशब्दात् इन् प्रत्ययः भवति। वातशब्दात् इन् प्रत्ययः भवति। कुक् आगमः अपि भवति, कुक् आगमः अपि भवति। वात कुक् इनि इति भवति। वात कुक् इनि, वात कुक् मध्ये ककारः अवशिष्यते, इन्, तर्हि वात क इन्, वातकिन् इति रूपं भवति। वातकिन्, वात क इन्, वातकिन् इति रूपं भवति। वातकिन् इति रूपं भवति। तस्मात् प्रथम एकवचने वातकी इति तत्र वातरोगवान् इत्यर्थे वातकी इति। द्वितीयम् उदाहरणमस्ति अतिसारकी इति उदाहरणम्। अतिसारकी इति उदाहरणं भवति। अतिसारकी इत्युदाहरणे तत्र किं भवति? अतिसारः नाम विरेचनं। यदा डिसेंट्री इत्यादिकं वयं वदामः तस्य अतिसारः इति तत्र संस्कृते अतिसाररोगवान् इत्यर्थः। अतिसारकी इति अतिसारशब्दः, अतिसारशब्दः अतिसारः अस्य अस्ति इति, अतिसारः अस्य अस्ति इति तत्र अतिसारः अस्य अस्ति इत्यर्थे अतिसारशब्दात् कुक् आगमः इन् प्रत्ययः। अतिसारशब्दात् कुक् आगमः इन् प्रत्ययः। तर्हि अतिसारकी, अतिसारकी इति रूपं भवति। अतिसार क इन्, अतिसारकिन् इति प्रातिपदिकम्, अतिसारकिन् इति प्रातिपदिकम्, अतिसारकिन् इति प्रातिपदिकात् प्रथम एकवचने अतिसारकी इति रूपं भवति। अतिसारकी इति। रोगे च अयम् इति व्याख्यानात् अत्र नियमः। रोगे च अयमिष्यते इति व्याख्यानमस्ति। अत्र वातः वातरोगः भवति इत्यर्थ एव अयं प्रयोगः भवति, अन्यथा तु न भवति। तदेव रोगे च अयम् इष्यते, न इह, न इह इति। न इह इत्युक्ते, न इह इत्युक्ते किं? तत्र तत्र किमस्ति? वातवती गुहा इति अस्ति। पश्यतु, वातवती गुहा। तत्र पश्यतु, अयं वातशब्दः रोगवाची न। वातवती गुहा इत्यत्र यत्र वातः अस्ति गुहायां, वातः अस्ति, वायुः अस्ति, काचित् गुहा, तत्र वातः अस्ति। वातः नाम प्रत्यक्ष वातः, सामान्यतः वायु, विंड इत्यर्थे। पूर्वोक्तवातः रोगः अस्ति। तर्हि यत्र वातः रोगः नास्ति तत्र तु किं भवति? तत्र अयं नियमः नास्ति। तत्र तु मतु प्रत्ययः भवति। वातवान्, वातवती, वातवती गुहा इति भवति। प्रत्युदाहरणं पश्यतु। कारणम् अत्र इन् प्रत्ययः कुक् आगमः न भवति। किमर्थं? वातकी गुहा इति प्रयोगः न भवति। किमर्थं?
गुहायाः वातरोगः नास्ति, तत्र ओरिजिनल वातः अस्ति, तद् भिन्नं। तर्हि रोगे च अयमिष्यते इति व्याख्यानं तस्य। अनन्तरं पिशाचाच्च इति एकं वार्तिकं तत्र अस्ति। पिशाचाच्च इति वार्तिकं, पिशाचाच्च इति वार्तिकं, पिशाच शब्दादपि किं भवति, पिशाच शब्दादपि इनि प्रत्ययः कुक् आगमः भवति। पिशाच शब्दादपि इनि प्रत्ययः कुक् आगमः भवन्ति। यत्र पिशाचाः सन्ति, पिशाचाः अस्य सन्ति इति पिशाचकी, यस्य पिशाचाः सेवकाः भवन्ति तादृश कुबेरः इति, कुबेर इत्यर्थे अपि यस्य प्रयोगः अस्ति, पिशाचकी इति प्रयोगः अस्ति। पिशाचाः अस्य सन्ति इत्यर्थे, पिशाचाः अस्य सन्ति इत्यर्थे पिशाच शब्दात् कुक् आगमः इनि प्रत्ययः च अनेन वार्तिकेन। अर्थात् वार्तिकस्य अर्थः अपि पिशाचाच्च इति स्पष्टं। पिशाचात् चकारग्रहणेन किं भवति, पिशाच शब्दात् किं भवति, पिशाचाद् इनिः प्रकृतेः कुक् च इत्यर्थः मनोरमायाम् अस्ति। मनोरमायाम् अस्ति किमस्ति, पिशाचात् इनिः प्रकृतेः कुक् च, पिशाचात् इनिः प्रकृतेः कुक् च इति तत्र वार्तिकम्, तत्र वार्तिकमस्ति, पिशाचात् इनिः प्रकृतेः कुक् च। तर्हि तदाधारेण किं भवति, पिशाचकी इति रूपं भवति। पिशाचाः अस्य सन्ति इत्यर्थे पिशाच शब्दात् कुक् आगमः इनि प्रत्ययः पिशाच क इन्, पिशाचकिन् इति प्रातिपदिकं, पिशाचकिन् इति प्रातिपदिकं भवति। पिशाचकिन् इति प्रातिपदिके सति तत्र किं भवति, पिशाचकी इति प्रथमा एकवचनं रूपं भवति, पिशाचकी इति प्रथमा एकवचनं। रैट। वयसि पूरणात् इति अग्रिमं सूत्रम्, वयसि पूरणात् इति अग्रिमं सूत्रम्, वयसि पूरणात्। अत इनि ढनौ इत्येव इनि सिद्धेः तत्रापि ठनादि बाधनार्थम् एतत् सूत्रम्। अत्रापि पश्यतु, वयसि पूरणात् इनिः इति अनुवर्तते, इनिः इति अनुवर्तते, तदस्य अस्ति अस्मिन् इति अनुवर्तते, तद्धिताः न्याप्रातिपदिकात् प्रत्ययः परश्च इति सर्वविदति। तत्र पूरणप्रत्ययान्तविषयः, पूरणप्रत्ययान्तशब्दौ प्रथमा द्वितीया इत्यादि वयं जानीमः। पूरणप्रत्ययान्तशब्दाः मासः, पञ्चमः, तृतीयः, चतुर्थः इत्यादि पूरणप्रत्ययान्तशब्दाः भवन्ति। तेभ्यः पूरणप्रत्ययान्तेभ्यः शब्देभ्यः किं भवति, वयसि, वयो वाचि, वयो अर्थे, वयो अर्थं दर्शयति। तत्र एतस्य एतावान् वयः जातम् इति पूर्णप्रत्ययान्तशब्दात् अवस्था, अवस्था वयसि इति अवस्था, पूर्णप्रत्ययान्तात् मत्वर्थे, पूर्णप्रत्ययान्तात् मत्वर्थे इनिः स्यात् वयसि द्योत्ये। वयसि, वयसि इति वयं वयसि प्रथमे इति वयं जानीमः। वयसि इत्युक्ते तत्र तस्य आयुः, वयसि इत्युक्ते आयुः, यदा आयुः यत्र दर्शयति, आयुः दर्शयति, तद् आयुः यदा दर्शयति तदा तस्मिन् अर्थे इति अर्थः। पूर्णप्रत्ययान्तात् मत्वर्थे, पूर्णप्रत्ययान्तात्, पूर्णप्रत्ययान्तशब्दः इत्युक्ते वयं जानीमः प्रथमा द्वितीया तृतीया इत्यादि पूर्णप्रत्ययान्ताः शब्दाः। तेभ्यः वयसि द्योत्ये, वयोवाचित्वे द्योत्ये, तत्र किं भवति, मत्वर्थे, मत्वर्थे किं भवति, कः प्रत्ययः भवति, इनि प्रत्ययः भवति, इनि प्रत्ययः भवति इति सूत्रार्थः। सूत्रार्थः तु मनोरमायामेव दत्तमस्ति। पूर्णप्रत्ययान्तात् मत्वर्थे इनिः स्यात् वयसि द्योत्ये इति। मासः संवत्सरः वा पञ्चमः अस्य अस्ति इति पञ्चम्युष्ट्रः इति, पञ्चम्युष्ट्रः तत्र कथमस्ति, यदा पश्यतु, एकः उष्ट्रः, तस्य वयोवाचित्वं वयः कः, वयः किम् इति दर्शयति। पञ्चमासस्य वा,
अथवा पञ्चवर्षस्य वा उष्ट्रः पञ्चमासस्य उष्ट्रः अथवा पञ्चवर्षस्य पञ्चमः मासः संवत्सरः वा अस्य अस्ति इति विग्रहवाक्यं कथमस्ति पञ्चमः मासः अथवा पञ्चमः संवत्सरः वा अस्य अस्ति इत्यर्थे पञ्चम इति पूर्णप्रत्ययान्तः शब्दः पञ्चम इति पूर्णप्रत्ययान्तः शब्दः पञ्चम इति पूर्णप्रत्ययान्तशब्दात् इनि प्रत्ययः अनेन सूत्रेण इनि प्रत्ययः तर्हि पञ्चम इनि पञ्चम इनि पञ्चम इनि पञ्चमिन् इति रूपं भवति पञ्चमिन् इति प्रातिपदिकं भवति पञ्चमिन् पञ्चमिन् इति प्रातिपदिकं भवति चेत् तस्य प्रथम एकवचने पञ्चमी इति भवति पञ्चमी उष्ट्रः पञ्चमी उष्ट्रः पञ्चमी पञ्चमिनौ पञ्चमिनः इति सिद्धरूपं पञ्चमी पञ्चमिनौ पञ्चमिनः इति सिद्धरूपं भवति तर्हि प्रथम पुरुष प्रथम एकवचनं पुल्लिङ्गे पञ्चमी पञ्चमी उष्ट्रः पञ्चम्युष्ट्रः इति प्रयोगः भवति पञ्चम्युष्ट्रः ठनादिबाधनार्थमिदं ठनादिबाधनार्थमिदम् इति ठनादिबाधनार्थमिदम् इत्युक्ते पूर्वप्रश्नः स एव प्रश्नः यदा अत इनि ठनौ इति सूत्रात् इनि इति वयं कर्तुं शक्नुमः न तर्हि पुनः किमर्थम् अत्र विशेषसूत्रस्य आवश्यकता पञ्चम इति अकारान्तशब्दः पञ्चम इति अकारान्तशब्दः चेत् अत इनि ठनौ इति सूत्रेण इनि प्रत्ययः तु भवत्येव तर्हि विशेषसूत्रस्य का आवश्यकता इति अत्रापि तदेव उत्तरं ठनादि बाधनार्थमिदम् अर्थात् इनेव भवति ठन् न भवति ठन् अत्र अपेक्षितं नास्ति मतुप् अपि अपेक्षितं नास्ति तदर्थं ठन् मतुप् इत्यादीनां बाधनार्थम् इदं सूत्रं पृथक् कृतम् आचार्येण इति ठनादि बाधनार्थमिदम् इति वाक्यं वयसि किं सूत्रे वयसि वयोवाचित्वं वयसि द्योत्ये इति किमर्थं यत्र वयसः द्योतनं नास्ति यत्र वयसः द्योतनं नास्ति तत्र तु अयम् इनि प्रत्ययः न भवति यदा उदाहरणं प्रत्युदाहरणं पश्यतु पञ्चमवान् ग्रामः इति तत्र प्रत्युदाहरणम् अस्ति पञ्चमवान् ग्रामः इत्युक्ते तत्र ग्रामरागः इत्यादि विषयः भवति पञ्चमवान् ग्रामः इति तत्र वस्तुतः संगीतविषयकः शब्दः एषः ग्रामरागः पञ्चमस्वरयुक्त इत्यर्थे अस्ति पञ्चमवान् ग्रामः इति ग्रामरागः कश्चन रागः ग्रामरागः तर्हि तस्य एवं तत्र पञ्चमस्वरः अपि भवति तद् पञ्चमयुक्त इत्यर्थे पञ्चमः अस्य अस्ति इति पञ्चमवान् ग्रामः इति ग्रामरागः कोऽपि स्यात् तावदेव अहं जानामि अग्रिमं सूत्रं सुखादिभ्यश्च तर्हि तत्र सुखादिगणे के शब्दाः भवन्ति तत्र सुखादिगणः इति अस्ति खलु तत्र के शब्दाः भवन्ति एकनिमेषः वयं ह्यः दृष्टवन्तः कियत्पर्यन्तं दृष्टवन्तः सुखादिभ्यश्च सुख दुःख तृप्त कृच्छ्र अस्र आस्र अलीक इत्यादि शब्दाः तत्र
तत्र सुखादिगणे एते शब्दाः भवन्ति। तेभ्यः शब्देभ्यः सुखादिगणपठितशब्देभ्यः मत्वर्थे इनि प्रत्ययः स्यात् इति सूत्रार्थः। सुखादिगणपठितशब्देभ्यः मत्वर्थे इनि प्रत्ययः स्यात् इति सूत्रार्थः। यदा सुखी दुःखी इत्यादि शब्दाः, सुखी इति शब्दः, सः सुखी अस्ति इति वयं वदामः। तर्हि तस्य कथं निष्पत्तिः? सुखी इति शब्दस्य सुखम् अस्य अस्ति इत्यर्थे, सुखम् अस्य अस्ति इत्यर्थे सुखशब्दात् इनि प्रत्ययः, सुखशब्दात् इनि प्रत्ययः, सुख इनि, सुख इनि। सुख इनि इति भवति चेत् सुखिन् इति शब्दः भवति। सुखिन् यस्य इति च इति अकारलोपः, सुख इन् सुखिन् इति शब्दः, सुखिन्। तस्य प्रथम एकवचने सुप्रत्यये सुखी इति रूपं भवति, सुखी इति रूपं भवति। दुःखम् अस्य अस्ति इत्यर्थे दुःखी, दुःखम् अस्य अस्ति इत्यर्थे दुःखी, दुःखिन् इति शब्दः भवति। दुःख इन् दुःखिन्, दुःखम् अस्य अस्ति इति दुःखिन् इति शब्दः प्रथम एकवचने दुःखी इति। तत्र एक गणसूत्रमस्ति, मालाक्षेपे इति गणसूत्रमस्ति। मालाक्षेपे इति गणसूत्रमस्ति। मालाक्षेपे इति माला शब्दात् क्षेपे अर्थे, क्षेपः नाम निंदा, गर्ह। माला शब्दात् निंदार्थे इनि प्रत्ययः भवति। माला शब्दात् निंदा अर्थे माली इति प्रयोगः। माली इति निंदा अस्ति। माली इत्युक्ते सः मालां धर्तुम् अधिकारी नास्ति, तदापि तस्मै मालां धारयति इत्यर्थे माली इति निंदा। सामान्यतः मालावान् नास्ति सः, परन्तु मालां स्थापयति तस्य उपरि। सः किमपि असमीचीनं कृतवान् इति कृत्वा चप्पल इत्यादिकं स्वीकृत्य मालां स्थापयति इति चिन्तयतु। तर्हि माला, सः माली भवति, निंदा अस्ति तत्र, तदर्थं माली इति। माला अस्तु। माला शब्दात् इन् प्रत्ययः भवति चेत् मालिन् इति शब्दः भवति। मालिन्, मालिन् इति शब्दः भवति। मालिन् इति शब्दः माली अस्ति। धर्मशील वर्णान्तात् च इति सूत्रम्। धर्मशील वर्णान्तात् च, एते शब्दाः अन्ते भवन्ति। धर्माद्यन्तादिः, धर्माद्यन्तात् इनिः मत्वर्थे इति। यदि यस्य कस्यापि शब्दस्य अन्ते धर्म शील वर्ण इति शब्दाः भवन्ति चेत् तेभ्यः प्रातिपदिकेभ्यः इनि प्रत्ययः भवति मत्वर्थे। धर्माद्यन्तात्, धर्माद्यन्तात् धर्म शील वर्ण एतदन्तात् इति। धर्म शील वर्ण एतदन्तात्, एतदन्तात् किं भवति? इनि प्रत्ययः स्यात् इत्यर्थः। मत्वर्थे, मत्वर्थे इनि प्रत्ययः स्यात्। मत्वर्थे इनि प्रत्ययः स्यात्। तर्हि उदाहरणं पश्यतु। ब्राह्मणधर्मी, ब्राह्मणशीली, ब्राह्मणवर्णी इत्यादि उदाहरणानि। ब्राह्मणधर्मी, ब्राह्मणशीली,
ब्राह्मणवर्णी इत्यादि इत्यादि शब्दाः भवन्ति। यदा धर्मान्तशब्दः धर्मशब्दः अन्ते भवति तस्य तत्र धर्मः ब्राह्मणस्य धर्मः ब्राह्मणधर्मः ब्राह्मणस्य धर्मः ब्राह्मणधर्मः ब्राह्मणधर्मः अस्य अस्ति इति विग्रहवाक्यं। ब्राह्मणधर्मः अस्य अस्ति इत्यर्थे ब्राह्मणधर्मशब्दाद् इन् तर्हि ब्राह्मणधर्मिन् इति शब्दः भवति, प्रातिपदिकं भवति। ब्राह्मणधर्मिन् इति प्रातिपदिकं भवति। ब्राह्मणधर्मी इति तस्य प्रथमा एकवचनं ब्राह्मणधर्मी इति। ब्राह्मणस्य शीलं ब्राह्मणशीलं ब्राह्मणस्य स्वभावः शीलं नाम स्वभावः ब्राह्मणशीलम् अस्य अस्ति ब्राह्मणशीलम् अस्य अस्ति इत्यर्थे ब्राह्मणशीलम् अस्य अस्ति इत्यर्थे तत्र किं भवति ब्राह्मणशीलशब्दाद् इन् प्रत्ययः ब्राह्मणशीलिन् इति प्रातिपदिकं ब्राह्मणशीलिन् प्रातिपदिकं ब्राह्मणशीलिन् इति भवति चेत् ब्राह्मणशीली इति प्रथमा एकवचनं। ब्राह्मणवर्णः अस्य अस्ति इति ब्राह्मणस्य वर्णः ब्राह्मणवर्णः ब्राह्मणवर्णः अस्य अस्ति इति ब्राह्मणवर्णशब्दात् इन् प्रत्ययः भवति ब्राह्मणवर्णिन् इति प्रातिपदिकं ब्राह्मणवर्णिन् इति प्रातिपदिकं भवति। तर्हि तत्र ब्राह्मणवर्णी इति भवति तस्य प्रथमा एकवचने। अग्रिमं सूत्रं हस्ताज्जातौ इति अग्रिमं सूत्रं हस्ताज्जातौ हस्तात् जातौ इति द्विपदं सूत्रं। जाति जातौ इत्युक्ते जातिवाचकः जाति विशेषं विशेष जातिं दर्शयति तत्र हस्तशब्दात् तत्र विशेष जाति अत्र मनोरमायां तथा किमपि दत्तं नास्ति तत्र किमपि न दत्तमस्ति। हस्तात् मत्वर्थे अस्ति हस्तात् मत्वर्थे इनिरेव समुदायेन जातिविशेषे गम्ये इत्यर्थः इति सूत्रार्थः। हस्तात् मत्वर्थे इनिरेव स्यात् समुदायेन जातिविशेषः यत्र गृह्यते जातिविशेषः यत्र गृह्यते तत्र यदा पश्यतु हस्ति इति उदाहरणं जातिविशेषः हस्ति इत्युक्ते गजः हस्तः अस्य अस्ति हस्तः इति तत्र हस्तः हस्तीनां हस्तः नाम सूण्ड् इति भवति खलु तस्य सूण्ड् अस्ति तस्य हस्तमिति तत्र नाम वस्तुतः तस्य पादाः सन्ति हस्तं नास्ति हस्तम् इत्युक्ते तत्र वस्तुतः तस्य नासिका दीर्घनासिका सूण्ड् इति वदति। हस्तः अस्य अस्ति इत्यर्थे हस्तः अस्य अस्ति इत्यर्थे हस्तशब्दात् इन् प्रत्ययः भवति हस्तशब्दात् इन् प्रत्ययः हस्तशब्दात् इन् प्रत्ययः भवति चेत् हस्तिन् इति रूपं भवति प्रातिपदिकं हस्तिन् इति हस्ति हस्तिनौ हस्तिनः इति सिद्धरूपं हस्ति हस्तिनौ हस्तिनः इति सिद्धरूपं। तर्हि शब्दव्युत्पत्ति एवं भवति हस्तः एकवचनमेव भवति कारणं तद् एकमेव अस्ति खलु सूण्ड् तर्हि हस्तः अस्य अस्ति हस्तः अस्य अस्ति इत्यर्थे हस्ती इति शब्दः। जातौ इति किमर्थम् जातिविशेषे एव किमर्थम् इति प्रश्नः। तर्हि तस्य उत्तरमस्ति
यत्र सामान्यविवरणं भवति यत्र जाति नास्ति प्रत्युदाहरणं पश्यतु हस्तवान् पुरुषः हस्तवान् पुरुषः हस्तवान् पुरुषः इत्यत्र किं नास्ति तत्र तु जाति अतिरिक्तमस्ति जाति नास्ति अत्र हस्तवान् पुरुषः सामान्यं तत्र एवमस्ति अत्र जाति विशेषः नास्ति जाति अतिरिक्तमस्ति जाति अतिरिक्तमस्ति इति कृत्वा तत्र किं नास्ति इनि प्रत्ययः नास्ति तत्र मतु प्रत्ययः भवति हस्तः अस्य अस्ति इति हस्तवान् पुरुषः वर्णात् ब्रह्मचारिणी एक निमेषः मह्यमेक एक निमेष करिष्यामि अग्रे गच्छामः मम एक दूरवाणी मध्ये आयाति चेत् अहं किञ्चित् स्थगयामि अर्जेण्ट् अस्ति अस्तु अग्रिमं वर्णात् ब्रह्मचारिणी इति अस्ति वर्णात् ब्रह्मचारिणी इति तत्र अग्रिमं सूत्रं वर्णात् ब्रह्मचारिणी इत्यत्र किमस्ति वर्णात् ब्रह्मचारिणी इति द्विपदं सूत्रं वर्णात् ब्रह्मचारिणी इति द्विपदं सूत्रम् इनि इति तदस्य अस्ति अस्मिन् इति तत्र अनुवृत्तिः भवति इनि प्रत्ययः वर्ण इति प्रातिपदिकात् ब्रह्मचारी अर्थः अर्थे वाच्ये ब्रह्मचारी वर्णशब्दात् मत्वर्थे इनिरेव समुदायेन ब्रह्मचारिणि गम्ये इत्यर्थः ब्रह्मचारी इत्यर्थे वर्णी इत्युक्ते ब्रह्मचारी इत्यर्थः वर्णी इत्युक्ते ब्रह्मचारी इत्यर्थः वर्णशब्दात् मत्वर्थे इनिरेव समुदायेन किं ब्रह्मचारिणि गम्ये ब्रह्मचारी इत्यर्थे गम्ये इत्यर्थः ब्रह्मचारी इत्यर्थे गम्ये किं भवति ब्रह्मचारी इत्यर्थे गम्ये वर्णशब्दात् वर्णप्रातिपदिकात् ब्रह्मचारी वाच्ये मत्वर्थे इनि प्रत्ययः भवति वर्णः अस्य अस्ति इति वर्णः इत्युक्ते ब्रह्मचर्यम् इत्यर्थः अत्र अत्र वर्णः इति शब्दस्य ब्रह्मचर्यम् इत्यर्थः वर्णः ब्राह्मणात् इतर वर्णो पश्यतु अत्र उपनयनं सः अस्य अस्ति इति विग्रहः तत्र वर्णः ब्राह्मणादि तत्तत् वर्ण उचित वसन्तादि कालम् उपनयनं स अस्य अस्ति इति विग्रहः अर्थात् एकैकस्य वर्णः ब्राह्मणादि तत्तद् वर्ण उचित वसन्तादि काल उपनयनम् एकैककालस्य तेषाम् उपनयनं तेषां निश्चितं भवति तदा तेषाम् उपनयनादिकं निश्चितं भवति तद् तद् यत्र तद् ब्रह्मचर्यमिति भवति तदा उपनयन उत्तरकालः ब्रह्मचर्यकालः अध्ययनकालः इति उच्यते तर्हि तदेव वर्णः इति वर्णी इति प्रयोगः भवति वर्णी इति प्रयोगः अस्तु तर्हि वर्णशब्दात् वर्णात् ब्रह्मचारिणी इति सूत्रेण इनि प्रत्ययः इनि प्रत्ययः भवति वर्णिन् इति शब्दः भवति वर्णिन् इति शब्दः भवति
वर्णी इति प्रथम एकवचनं। पुष्करादिभ्यः देशे पुष्करादिगणः पुष्करादिगणः गणपठितशब्देभ्यः पुष्करादिगणपठितशब्द पुष्कर पद्म उत्पल तमाल कुमुद नड कपित्थ विस मृणाल कर्दम शालूक विगर्ह करीश शिरीष यवास प्रवाह हिरण्य इत्यादि इत्यादि बहवः सरोज राजीव नालीक सरोरुह पुटक अरविंद अंभोज अब्ज कमल पयस् इति पुष्करादिः। एते सर्वे शब्दाः पुष्करादि गणपठित शब्दाः। एतेभ्यः शब्देभ्यः देशे वाच्ये इनि प्रत्ययः भवति। पुष्कर शब्दात् मत्वर्थे इनिरेव स्यात् देशे गम्ये इति सूत्रार्थः। पुष्कर शब्दात् पुष्करादि शब्देभ्यः इति अस्ति। वस्तुतः सर्वे शब्दाः तत्र भवन्ति तेभ्यः, केवलम् एकः शब्दः नास्ति। तर्हि पुष्करादिभ्यः देशे वाच्ये तत्र देशे वाच्ये तत्र इनि प्रत्ययः भवति। पुष्करो नाम सरोवरः, पुष्करो नाम सरोवरः भवति। पुष्करं पुष्करः अस्य अस्य अस्मिन् अस्ति इत्यर्थे देशवाचकशब्दः पुष्करिणी। पुष्कर शब्दः इन्न ङीष, पुष्कर शब्दात् इन्न ङीष इनि प्रत्ययः। एकनिमेषः। क्षम्यताम्। अस्तु, तर्हि पुष्करिणी इति पुष्करशब्दात् इन्न ङीष पुष्करिणी इति शब्दः भवति। अस्तु, तदनन्तरं पुनः पद्मिनी इति शब्दः। सोऽपि शब्दः एवमेव पद्म, यदा यदा पद्मिनी इति यदा सोऽपि तादृशः अस्ति। पुष्करं पद्मं वा अस्य अस्ति इति यदा सैव छोटे छोटे तालाब जो रहता है तत्र वस्तुतः पद्मानि भवन्ति, तादृश प्रदेशः पद्मिनी, पद्मिनी देशः, पद्मिनी देशः। पद्मं पद्मम् अस्य अस्ति इति
पत्मिनी इति। देशवाचकत्वं यत्र अस्ति तत्रैव भवति, अन्यत्र न भवति। पुष्करवान् करी इति प्रत्युदाहरणम्। प्रत्युदाहरणमस्ति पुष्करवान् करी। पुष्करवान् करी इति तत्र प्रत्युदाहरणमस्ति। किमर्थं तत्र पुष्करवान् करी इति? तत्तु देशवाचकस्य विषयः नास्ति, तत्तु कस्यचित् गजस्य विशेषणमस्ति। तत्र तु अयं विषयः नास्ति। हति इत्यर्थे अस्ति, तत्र इनि प्रत्ययः पुष्करवान् इति तदा प्रयोगः अस्ति। अस्तु, बाहु ऊरु पूर्वपदात् बलात्। बाहु ऊरु पूर्वपदात् बल शब्दात् बाहुबल ऊरुबल इति शब्दाः। बाहुबलः यदा बल शब्दः उत्तरपदं, पूर्वपदं बाहु अथवा ऊरु। यदि एवं प्रातिपदिकं भवति चेत् तस्मात् इन् प्रत्ययः भवति। शब्दः बाहुबली इति शब्दः। बाहुबली इति शब्दः तत्र पश्यतु। बाहु इति पूर्वपदं, बल इति उत्तरपदं। बाहु ऊरु एतेभ्यः बलशब्दान्तेभ्यः प्रातिपदिकेभ्यः मत्वर्थे इनि प्रत्ययः स्यात्। सूत्रपार्थिकस्य अर्थः अत्र दत्तः अस्ति। बाहु ऊरु एतत् पूर्वपदकात् बलशब्दान्तात् मत्वर्थे इनि प्रत्ययः एव, इनिरेव इत्यर्थः। तर्हि तत्र बाहुबली, बाहुबलम् अस्य अस्ति, बाहुबलम् अस्य अस्ति इत्यर्थे, बाहुबलम् अस्य अस्ति इत्यर्थे बाहुबल शब्दाद् इनि प्रत्ययः। बाहुबल इनि बाहुबलिन् इति शब्दः भवति। बाहुबलिन्। बाहुबलिन् इति शब्दः भवति चेत् बाहुबलिन् इति शब्दात् प्रथमा एकवचने बाहुबली इति रूपं भवति। ऊरुबलं यस्य अस्ति अस्य अस्ति इति ऊरुबली। ऊरुबलम्, ऊरोः बलमस्ति। यदा दुर्योधनः, तस्य दुर्बलता अस्ति ऊरुबलं नासीत्। यदा ऊरुबलं यस्य अस्ति ऊरुबली। यदा मल्लाः भवन्ति, मल्लयोद्धारः भवन्ति, तेषाम् ऊरुबलम् इति। ऊरुबलम् अस्य अस्ति इति ऊरुबलशब्दात् इन् प्रत्ययः ऊरुबलिन् इति शब्दः सुप्रत्यये तत्र पुनः ऊरुबली इति शब्दः भवति। अस्तु, अत्र तिष्ठामः।